श्रीशक्तिशिवा ऊचतुः नमस्ते गणनाथाय गणानां पतये नमः। भक्तिप्रियाय देवेश भक्तेभ्यः सुखदायक स्वानन्दवासिने तुभ्यं सिद्धिबुद्धिवराय च नाभिशेषाय देवाय ढुण्ढिराजाय ते नमः। वरदाभयहस्ताय नमः परशुधारिणे नमस्ते शृणिहस्ताय नाभिशेषाय ते नमः। अनामयाय सर्वाय सर्वपूज्याय ते नमः। सगुणाय नमस्तुभ्यं ब्रह्मणे निर्गुणाय च ब्रह्मभ्यो ब्रह्मदात्रे च गजानन नमोऽस्तु ते। ज्येष्ठाय चादिपूज्याय ज्येष्ठराजाय ते नमः। मात्रे पित्रे च सर्वेषां हेरम्बाय नमो नमः। अनादये च विघ्नेश विघ्नकर्त्रे नमो नमः। विघ्नहर्त्रे स्वभक्तानां लम्बोदर नमोऽस्तु ते। त्वदीयभक्तियोगेन योगीशाः शान्तिमागताः किं स्तुवो योगरूपं तं प्रणमावश्च विघ्नपा तेन तुष्टो भवस्वामिन्नित्युक्त्वा तं प्रणेमतुः। तावुत्थाप्य गणाधीश उवाच तौ महेश्वरौ श्रीगणेश उवाच भवत्कृतमिदं स्तोत्रं मम भक्तिविवर्धनं भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तदा धनधान्यादिकं सर्वं लभते तेन निश्चितम् इति शिवशक्तिकृतं श्रीगणाधीशस्तोत्रं सम्पूर्णम्।